हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 28तमः दिनम्। त्रयस्त्रिंशत्तमः श्लोकः। अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अत्र पदच्छेदः। अथ चेत् त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। इमं धर्म्यं तत्र अनुस्वरसन्धिः, धर्म्यं सङ्ग्रामं तत्रापि पुनः सङ्ग्रामं न तत्रापि अनुस्वरसन्धिः, ततः स्वधर्मं कीर्तिं च अनुस्वरसन्धिः हित्वा पापम् अवाप्स्यसि। पदपरिचयं पश्यामः। अत्र अथ शब्दस्य वस्तुतः अतः स्तो इत्येव तत्र अर्थः भवति। चेत् त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः अत्रापि अभ्युपेत्यवादः दृश्यते। अत्र अभ्युपेत्यवादत्वेनापि तन्निमित्तमपि अथशब्दः इति स्वीकर्तुं शक्यते। पुनः करिष्यसि ततः स्वधर्मं पदं दृष्टवन्तः। सङ्ग्रामं नाम युद्धम् इत्यर्थः। सङ्ग्रामं युद्धम् इत्यर्थः। पुनः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि प्राप्नोषि इति तत्र अर्थः अस्ति। अग्रे अन्वयं पश्यामः चेत् अथ चेत् त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि। If you don't perform this dharma yuddham tatah swadharmam kirtim cha hitva, by losing swadharma and kirti hitva papam avapsyasi, you acquire the papam. अत्र सरलः अर्थः वर्तते. So first part is very clear. अथ चेत् त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि चेत्, यदि त्वं युद्धं न करोषि न करिष्यसि चेत् किं भवति? स्वधर्मः नष्टः भवति, तथा तेन कीर्तिः अपि न भवति, अतः तदेव नास्ति, तेन पापमपि भवति इति तत्र उच्यते. अत्र मुख्यतया स्वधर्मस्य नाशः तद्भिन्नं, तद् अस्माभिः ज्ञातम्. अत्र कीर्तिः पापम् इत्यत्र पश्यामः चेत् एतद्द्वयमपि युद्ध अकरणस्य फलम्. अत्र यत् विहितं कर्म अस्ति तस्य कर्मणः आकरणे एतद् द्वयमपि फलं भवति. वस्तुतः अयं दोषः इति उच्यते. यद् विहितं कर्म अस्ति तद् अवश्यं करणीयमेव. यदि तद् न क्रियते, यदि तद् विहितं कर्म न क्रियते, तद् प्रत्यवायदोषः इति शास्त्रे उच्यते. तन्नाम प्रत्यवाय नाम विहितं किञ्चित् न कृतम् इति तत्र भावः. सः दोषः एव. तेन दोषेण अथवा तादृशकर्मणा, इत्युक्ते कर्म अकरणेन यत् कर्म तेन क्रियते, तेन कर्मणा यत् फलं भवति तत्रापि दृष्टं फलम् अदृष्टं फलम् इति द्वयं भवति. अत्र कीर्ति तथा पापम् एतद्द्वयमपि तादृश प्रत्यवायदोषेण उत्पन्नं फलम् इदं द्वयम्. अत्र कीर्तिं हित्वा इत्यनेन अकीर्तिः अत्र उच्यते. अकीर्तिः भवति तथा पापं भवति. अत्र अकीर्तिः इति दृष्टं फलं, तथा पापम् इति अदृष्टं फलम्. अत्र अकीर्तिः, अत्र कीर्तिः न भवति तद् भिन्नं, तदपेक्षा अकीर्तिः अपि भवति, तद् दृष्टं फलम्. पापम्
अदृष्टं फलम् अतः युद्ध अकरणेन अदृष्टं फलं पापमपि प्राप्नोति इति अत्र उच्यते अत्र एतादृशं किमर्थम् उच्यते चेत् एतद् प्रथमम् अर्जुनस्य वादः प्रथमाध्याये कथमासीत् श्लोका नंबर 36 I guess 36 अत्र एता 35 एतान् न हन्तुम् इच्छामि ज्ञातो अपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नो मही कृते. So even after getting all three lokas, I don't want to kill them. तथा अत्र उच्यते even if I get killed, that is fine, but I don't want to kill them. निहत्य धार्तराष्ट्रान् नः का प्रीतिः स्यात् जनार्दन पापमेव आश्रयेदस्मान् हत्वा एतान् आततायिनः. So by killing these people, we only attain or gain only the papam. So that is his argument for escaping from the yuddham. He says that by killing we get the papam. That's what he says here. And again in the shloka number 40s we have some shloka. Atra, this is a summary of whatever we saw in the first adhyaya. I think we have seen it earlier. So aho batha mahat papam kartum vyavasita vayam यद् राजसुखलोभेन हन्तुं स्वजनम् उद्यताः. अत्र वयं सर्वे अपि महत् पापं कर्तुम् अत्र सम्मिलिताः स्मः इति तत्र उच्यते. अत्र तेन किम् अवगतम् अत्र यद् अस्माभिः अत्र क्रियते तेन पापमेव भवति इति अत्र द्विवारं तेन अर्जुनेन उक्तम्. तस्य उत्तरं तु अत्र उच्यते. सो अत्र किम् उच्यते यदि इदं धर्म्यं संग्रामं न करिष्यसि तर्हि अकीर्तिः भवति तेन पापमेव भवति इति अत्र उत्तरं. किमर्थं पापम् अत्र स्वधर्मत्यागः अत्र पापाय कल्पते इति तत्र भावः. अत्र स्वधर्मः न त्यक्तव्यः तेन तत्र पापमेव भवति इति अत्र तात्पर्यं. So this swadharma, when he says the swadharma, it is अस्मिन् प्रसङ्गे क्षत्रिय धर्मः इति उच्यते. अत्र वर्णानुगुणं तत्र धर्माः भवन्ति. तत्र ते धर्माः स्वधर्माः इति उच्यन्ते. आधुनिककाले वृत्त्यनुगुणम् अत्र अस्माभिः यत् करणीयं तत् बेसिकली ड्यूटी इति स्वीकर्तुं शक्नुमः. So whatever we are supposed to do, we have to do that at any time. So तथा अर्थः अधुना भवति. परन्तु तत्रापि स एव अर्थः. तदानीं तत्र वर्ण विभागः आसीत्. अधुनापि दृश्यते परन्तु महता न दृश्यते. अस्तु, अतः अत्र तात्पर्यं तु अस्माकं यत् करणीयं तत् करणीयमेव, तस्मात् पलायनं मास्तु इति अत्र तात्पर्यम्. अतः अत्र किम् उच्यते कीर्तिः न भवति पापमेव भवति इति अत्र उत्तरम्. अग्रे अत्र कीर्तिं च हित्वा इति अस्ति. अत्र कीर्तिं च हित्वा अकीर्तिः भवति तद् दृष्टं फलम्. अत्र कीर्तिं च हित्वा नाम अत्र अर्जुनस्य काचित् कीर्तिः पूर्वमेव अस्ति इति एव तत्र भावः. अत्र का कीर्तिः तस्य अस्ति इति पृच्छामः चेत् of course he has achieved many things in the life till before that yuddham. So they like one of them is given here is Mahadevadi Samagama Nimitta Kirtihi yata tatra uchyate. So he has fought with Mahashiva or Mahadeva Shiva to get that astram, right? So that's again because of that he fought with Krishna, the Shiva, and he got the astram. So he has that kirti. So it's one of the examples here he has given here. So like that he will lose that kirti and he gain the kirti in the ihaloka and he gets the papam in the paraloka. So tatha artha atra. Punaha vyakhyana pashyamaha. Atha chet tvam imam dharmyam nama dharmat anapetam vihitam sangramam विहितं कर्म तत्नाम युद्धकरणं संग्रामं युद्धं न करिष्यसि चेत् ततः तदकरणात् स्वधर्मं कीर्तिं च तन्नाम महादेवादि समागम निमित्तां कीर्तिं च हित्वा केवलं पापम् अवाप्स्यसि न केवलं
स्वधर्मकीर्तिपरित्यागः अन्यदपि भवति इति अग्रिमश्लोके उच्यते एतत् पुनः पूर्वपीठिका अस्तु. So from 34 again till 37 we have this similar thing. Basically from the dharma drishtya तत्र शोकः तत्र शोकस्य कारणं नास्ति, युद्धं करणीयमेव इति तत्र बोध्यते. So this is all these 7 shlokas are the direct answer for his initial Arjuna's statements. In the all first chapter, he talks about, in the Arjuna doesn't talk about Atma and everything, or even Anatma also doesn't talk much. He just talks that from the adharma drishti, it is adharma, and so yuddha karanam is not right. That's what he says. And answer for those shlokas are these 7 shlokas. And before this, the Atma Vichara was done. And the overall uddesha of Krishna here is, he first tries to say, Atma Drishtya Shokaha Na Karaniyaha. That's the ultimate thing. You should realize or you should understand what the Atma is or who are you, that you have to understand. If you are having difficulty in understanding that, then it comes down a little bit down, saying that, okay, even if you think the Sharirams are the Atma and you are killing the Shariram and so they are also dying, even in that case, you don't need to worry because they are all temporary. This is a normal statement. He comes down and says with Anatma Drishti. Even if you have trouble in understanding that part, he comes down to the ground saying that Adharma Drishtyapi Shokaha Na Karaniyaha iti tatra agre uchyate. So even if you take morally, ethically, if you think killing somebody is wrong, even that is not wrong. That is not wrong because atra swajana rakshanam kriyate, tatha dharma rakshanam kriyate, ataha shokaha na karaniyaha. So he actually tries to address all 3 category of people. Those who have matured, for them atma drishtya shokaha na karaniyaha. Those who sees these things as temporary, but still they don't believe in the Atma and the Shastram and other things. For them also shokaha na karaniyaha. Those who are not even started this journey, those who just do the regular vyavahara, for them, according to moral and ethics, right? Even then, the shokaha na karaniyaha. So tatha, he tries to address all 3 segments of people here. Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you are interested, you can also join these live sessions using the link given in the description. If you like, you can also share this video with others and subscribe to this channel. धन्यवादः. वयं पुनः मिलिष्यामः.